श्रीमङ्गलकवचम्। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः। भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा। चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः। कटिं मे भूमिजः पातु ऊरू पातु गदाधरः। जानुजङ्घे कुजः पातु पादौ भौमः सदा मम। सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलेहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा। अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं। व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि। तेषां शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः। महान्धतमसे प्राप्रे मार्तण्डस्योदयादिव। विलयं यान्ति पापानि शतजन्मार्जितानि वै। श्रीऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः। भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा। चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः। कटिं मे भूमिजः पातु ऊरू पातु गदाधरः। जानुजङ्घे कुजः पातु पादौ भौमः सदा मम। सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलेहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा। अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं। व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि। तेषां शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः। महान्धतमसे प्राप्रे मार्तण्डस्योदयादिव। विलयं यान्ति पापानि शतजन्मार्जितानि वै। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः। भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा। चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः। कटिं मे भूमिजः पातु ऊरू पातु गदाधरः। जानुजङ्घे कुजः पातु पादौ भौमः सदा मम। सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलेहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा। अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि। तेषां शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः। महान्धतमसे प्राप्रे मार्तण्डस्योदयादिव। विलयं यान्ति पापानि शतजन्मार्जितानि वै। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः। भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा। चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः। कटिं मे भूमिजः पातु ऊरू पातु गदाधरः। जानुजङ्घे कुजः पातु पादौ भौमः सदा मम। सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलेहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा। अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि। तेषां शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः। महान्धतमसे प्राप्रे मार्तण्डस्योदयादिव। विलयं यान्ति पापानि शतजन्मार्जितानि वै। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः। भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा। चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः। कटिं मे भूमिजः पातु ऊरू पातु गदाधरः। जानुजङ्घे कुजः पातु पादौ भौमः सदा मम। सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलेहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि तेषां शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः महान्धतमसे प्राप्रे मार्तण्डस्योदयादिव विलयं यान्ति पापानि शतजन्मार्जितानि वै। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः। भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा। चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः। कटिं मे भूमिजः पातु ऊरू पातु गदाधरः। जानुजङ्घे कुजः पातु पादौ भौमः सदा मम। सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं। भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलेहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा। अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं। व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि। तेषां शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः। महान्धतमसे प्राप्रे मार्तण्डस्योदयादिव। विलयं यान्ति पापानि शतजन्मार्जितानि वै। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः। भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा। चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः। कटिं मे भूमिजः पातु ऊरू पातु गदाधरः। जानुजङ्घे कुजः पातु पादौ भौमः सदा मम। सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं। भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभम्। भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलेहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा। अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं। व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि। तेषां शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः। महान्धतमसे प्राप्रे मार्तण्डस्योदयादिव। विलयं यान्ति पापानि शतजन्मार्जितानि वै। श्रीऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः। भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा। चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः। कटिं मे भूमिजः पातु ऊरू पातु गदाधरः। जानुजङ्घे कुजः पातु पादौ भौमः सदा मम। सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं। भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं। भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलेहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा। अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि। तेषां शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैनं व्यथयन्त्यस्मान् मृगपक्षिगजादयः। महान्धतमसे प्राप्रे मार्तण्डस्योदयादिव। विलयं यान्ति पापानि शतजन्मार्जितानि वै। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमवाप्नोति ह्यपरो धनदो युवा। इति श्रीऋणमोचनमङ्गलस्तोत्रं सम्पूर्णम्।